नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अयं 22 पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 10 श्लोकान् पठामि। मातलिस्तस्य माहेन्द्रम् आमुमोच तनुच्छदम् यत्रोत्पलदलक्लैब्यम् अस्त्राण्यापुः सुरद्विषाम् अन्योन्यदर्शनप्राप्त विक्रमावसरं चिरात् राम रावणयोर्युद्धं चरितार्थम् इवाभवत् भुजमूर्धोरुबाहुल्यादेकोऽपि धनदानुजः ददृशे ह्ययथा पूर्वो मातृवंश इव स्थितः जेतारं लोकपालानां स्वमुखैरर्चितेश्वरम् रामस्तुलितकैलासमरातिं बह्वमन्यत तस्य स्फुरति पौलस्त्यः सीता संगमशंसिनी निचखानाधिकक्रोधः शरं सव्येतरे भुजे रावणस्यापि रामास्तो भित्त्वा हृदयमाशुगः विवेश भुवमाख्यातुम् उरगेभ्य इव प्रियम् वचसैव तयोर्वाक्यम् अस्त्रमस्त्रेण निघ्नतोः अन्योन्यजयसंरम्भो ववृधे वादिनोरिव विक्रमव्यतिहारेण सामान्याभूद्वयोरपि जयश्रीरन्तरावेदिर्मत्तवार्णयोरिव कृतप्रतिकृतप्रीतैः तयोर्मुक्तां सुरासुरैः परस्परशरव्राताः पुष्पवृष्टिं न सेहिरे अयशङ्कुचितां रक्षः शतघ्नीमथ शत्रवे हृतां वैवस्वतस्यैव कूटशाल्मलिमक्षिपत्। अत्र रघुवंशस्य 12 सर्गस्य कथावस्तुनि रामाय इन्द्रः स्वस्य रथं सारथिना सह दत्तवान् इति विषयः अस्माभिः दृष्टः। तदनन्तरं रावणः अपि बहुकालादनन्तरं युद्धाय सज्जः जातः इति अपि आशयः पूर्वस्य वर्गस्य अन्ते अस्माभिः दृष्टः अस्ति। इदानीम् अग्रे सरामः। We will start from श्लोका नंबर 88. रघुवंशस्य 12 सर्गस्य 88तमः श्लोकः। भुजमूर्धोरुबाहुल्यादेकोऽपि धनदानुजः ददृशे ह्ययथा पूर्वो मातृवंश इव स्थितः। इदानीमत्र रावणः एकाकी एव तत्र युद्धभूमौ आसीत्। एकाकी इत्युक्ते किमर्थं? बहवः राक्षसाः पूर्वमेव वानरसेनायाः हताः, अतः एकाकी, नो चेत् बहवः न्यूनाः राक्षसाः अवशिष्टाः आसन्, अतः तादृशः एकाकी एव सः युद्धभूमौ आसीत्। परन्तु एकाकी सन् अपि सः बहुभिः राक्षसैः वेष्टितः इत्येव अदृश्यत इति अत्र अस्मिन् श्लोके कालिदासेन आशयः उक्तः अस्ति। पश्यामः पदच्छेदः। भुज मूर्धा उरु बाहुल्याद् एकोऽपि धनदानुजः ददृशे हि अयथापूर्वः मातृवंशे इव स्थितः। किं क्रियापदं? ददृशे कर्मणि प्रयोगः अस्ति। अदृश्यत दृष्टः इति अर्थः। दृश इति धातुः तस्य कर्मणि लिट्लकारस्य, यदि कर्तरि लिट्लकारः स्यात् तर्हि तत्र ददर्श इति रूपं भवेत्। अत्र कर्मणि लिट्लकारस्य प्रथमपुरुषैकवचनं ददृशे इति अस्ति, इत्युक्ते अदृश्यत दृष्टः इति अर्थः। कः ददृशे इत्युक्ते कर्मपदं। नाउ द कर्मपद विल कम इन द प्रथमा। धनदानुजः इत्युक्ते रावणः, धनदस्य अनुजः, धनदः इत्युक्ते कुबेरः, धनं ददाति सः धनदः, अनुजः इत्युक्ते कनिष्ठभ्राता, तस्य धनदस्य अनुजः धनदानुजः। अयं धनदानुजः ददृशे इत्युक्ते सः अदृश्यत, ही वाज सीन। कर्मणि प्रयोगे अत्र प्रथमायां प्रयोगः वर्तते। केन ददृशे? हु सॉ धनदानुजः? अत्र कर्तृपदं नास्ति,
अतः युद्धभूमौ विद्यमानाः सर्वेऽपि योद्धारः सर्वैः सह तादृशः अदृश्यत इति आशयः। सर्वैः इति अध्याहारः क्रियते। धनदानुजः सर्वैः ददृशे, सर्वे एतं धनदानुजं ददृशुः, they all saw Ravana. कीदृशः अयं धनदानुजः? अयथापूर्वः एकः। अयथापूर्वः नयसमासः अस्ति। न यथापूर्वः। यथापूर्वः इत्युक्ते पूर्वं यथा आसीत्। तत्र समासे यथापूर्वः इत्यस्य यथाभूतः पूर्वः इति समासविग्रहः क्रियते। दिस् इस् केवलसमासः। केवलसमासः इत्युक्ते तत्पुरुषः, अव्ययीभावः, बहुव्रीहि, द्वन्द्वः इत्येतेषु चतुर्षु अस्य परिगणनं न भवति। केवलं सहसुपा इति सूत्रेण अस्य समासस्य निर्माणं भवति। अतः केवलसमासः इति नाम दीयते। यथाभूतः पूर्वः, यथा पूर्वम् अविद्यत तथा। पूर्वमित्युक्ते कदा? प्रारंभे रावणेन सह महती राक्षससेना आसीत्। So earlier he was accompanied by a huge army. All that army has now been destroyed. अतः अयथा पूर्वः। वर्तमानस्थितिः कथमस्ति? रावणस्य सेनायाः नाशः जातः, रावणः एकाकी अस्ति। अतः अयथा पूर्वः, यथाभूतः पूर्वः नास्ति। इत्युक्ते यथा तस्य समीपे पूर्वं सर्वा सेना अविद्यत, तादृशी सेना इदानीं नास्ति। सेनायाः विनाशः जातः, सः एकाकी अवशिष्टः। सः एव अर्थः अत्र अग्रे अपि उच्यते, एकः। एकः सन् राक्षससेना सकला नष्टा जाता, एकः रावणः अवशिष्टः। अतः अयथापूर्वः एकः इति निर्देशः। एतादृशः अयथापूर्वः एकः सन् अपि अयं धनदानुजः कथम अदृश्यत? So in spite of the fact that he was all alone or surrounded by a very small number of Rakshasas, still how he was appearing. Look at the way Kalidasa puts this very subtly. Matruvamshe sthitah. अयथापूर्वः एकः धनदानुजः मातृवंशे स्थितः अदृश्यत। कः अस्य शब्दस्य अर्थः? मातृवंशः इत्युक्ते मातुः वंशः। वंशः इत्युक्ते गोत्रं, कुलं। रावणस्य पिता विश्रवाः अयं ब्राह्मणः आसीत्, परन्तु रावणस्य माता कैकसी सा राक्षसी आसीत्। So Ravana was a hybrid of Brahmanas and Rakshasas. So he had his paternal relatives who were all Brahmanas, and he had his maternal relatives all Rakshasas. सर्वेपि राक्षसाः रावणस्य मातृवंशीयाः आसन्. This is the reference that Kalidasa uses. So मातृवंशे स्थितः इत्युक्ते राक्षसवंशे स्थितः इत्युक्ते राक्षसैः समावृतः. He was surrounded by the Rakshasas. मातृवंशे इत्युक्ते राक्षसानां समूहे स्थितः एव सः अदृश्यत. रावणः एकाकी सन् अपि राक्षसैः समावृतः एव दृश्यते स्म. रावणं परितः अनेके राक्षसाः आसन् इत्येव तत्र युद्धभूमौ उपस्थिताः सर्वेपि योद्धारः अपश्यन् इति आशयः. So let's see the shloka once again. अयथापूर्वः एकः अपि धनदानुजः मातृवंशे स्थितः इव ददृशे. एकाकी सन् अपि बहुभिः राक्षसैः आवृतः सः अदृश्यत. केन कारणेन? Now again, very beautiful reasoning given by Kalidasa over here. एकः अस्ति चेत् बहवः राक्षसाः तत्र आसन् इति किमर्थं दृश्यते स्म? भुजमूर्धोरुबाहुल्यात्. भुज मूर्धा उरुबाहुल्यात्. भुज इत्युक्ते हस्तः, मूर्धा इत्युक्ते मस्तकम्, उरुः इत्युक्ते थाय्, जानुपरिभागः,
लेग और फीट इति सामान्यरूपेण अस्मिन् सन्दर्भे वक्तुं शक्यते। एतेषां सर्वेषां द्वन्द्वसमासः। सो भुजौ च मूर्धा च उरु च। Ravana has two hands, one head, and two legs. So bhujau cha, मूर्धा च, उरु च, एतेषां सर्वेषां द्वन्द्वसमासेन भुजामूर्धोरवः तथा च तेषां बाहुल्यं प्राचुर्यम्. So Ravana technically had 10 heads, therefore 20 hands, and therefore 20 legs. अतः दशमूर्धानः विंशतिः भुजाः विंशतिः ऊरवः आसन् अतः. So if you see something with say 10 heads and 20 hands and 20 legs, obviously it will appear that many of them are staying at the same place. So tam ekam api drishtva atra bahavaha rakshasaha santi. So this is an observation that he has say 10 heads and 20 hands. All of us can do it. Translating that into this particular conclusion, ataha saha matruvamshe sthitaha iva drishyate sma, is the pratibha. So atra etat sarvam drishtva bahavaha rakshasaha santi iti tatra yuddha bhumau bhasate sma iti ashayah. अन्वयं पश्यामः। अयथा पूर्वः हि एकः अपि धनदानुजः भुजमूर्धोरुबाहुल्यात् मातृवंशे इव स्थितः ददृशे। कुबेरस्य अनुजः रावणः राक्षससेनायाः नाशेन एकः एव अवशिष्टः सन् अपि स्वस्य 10 मस्तकैः 20 बाहुभिः 20 च पादैः राक्षसगणेन परिवृतः इव अदृश्यत। पुस्तके दत्तः अर्थः। एकोऽपि रावणः भुजानां शिरसां पादानां च बाहुल्यात् अनेकरक्षः परिवृतः इव दृष्टः। रघुवंशस्य 12 सर्गस्य 89तमः श्लोकः। जेतारं लोकपालानां स्वमुखैरर्चितेश्वरं रामस्तुलितकैलासम् अरातिं बहुमन्यत. Very subtle and beautiful thought expressed by Kalidasa over here. Tatra yuddha bhumau ravanam drishtva. Ayam ravanaha महापराक्रमी अस्ति, शूरः अस्ति, तस्य सकाशे महत् बलं वर्तते इति रामः अचिन्तयत्. So here is a very important teaching that a warrior should never think of another warrior as a secondary, or he should not think of himself as more than his opponent. He should always properly evaluate the weaknesses and strengths of both the parties, and that's exactly what Rama has done over here. He evaluates, as you can see in this shloka, he evaluates 3 different qualities of Ravana and says that Ravana bahuparakrami asti, बहुधैर्यवान् अस्ति, तस्य सकाशे महद्बलं वर्तते इति सर्वम् अत्र रामेण रावणस्य विषये चिन्तितम् अस्ति. अयं विषयः अत्र कालिदासेन उपस्थापितः वर्तते. पश्यामः। जेतारं लोकपालानां स्वमुखैः अर्चितेश्वरं रामः तुलितकैलासम् अरातिं बहुमन्यत. किं क्रियापदम्? अमन्यत, अचिन्तयत् इति आशयः. He thought. कः अमन्यत? रामः. किम् अमन्यत? बहु अमन्यत. बहु, अतीव इत्याशयः. So अस्य पराक्रमः. All this will come in the remaining 3 padas. I'm just enumerating over here. अस्य पराक्रमः बहु अस्ति, अस्य धैर्यं बहु अस्ति, अस्य बाहुबलं बहु अस्ति, अतः अयं मया सह योद्धुं योग्यः अस्ति इति रामः अमन्यत. Not looking down at your opponent, treating your opponent equivalent to you or at sometimes better than you इति अत्र आशयः वर्तते. पश्यामः क्रमेण. कं बहु अमन्यत? अरातिं. रामस्तुलितकैलासम् अरातिम्. अरातिः इत्युक्ते शत्रुः. अत्र अस्मिन् सन्दर्भे रावणः.
न राति सुखम, राति इत्युक्ते ददाति, न राति सुखम इति अरातिः. This rati reminds me of something very interesting. This ra iti adadiganasya dhatuः अस्ति. How are the forms? Rati, ratah, ranti, rasi, rathah, rath, rami, ravah, ramah. अतः रा धातोः उत्तमपुरुषस्य बहुवचनस्य रूपं रामः इति वर्तते. So just by looking at the word Ramaha, if you blindly say that this is Subanta and Rama Shabdasya Prathama Ekvachanam, you can be wrong at times. So simply by looking at the word without looking at the context, it is always harmful, it is always risky to conclude whether a pada is Subanta or Tinganta. Another example is Phalani. Phalatu, Phalatam, Phalantu, Phala, Phalatam, Phalata, Phalani, Phalava, Phalama versus Phalam, Phale, Phalani. So this Rama and Phalani are like two of my favorite examples that show that you cannot randomly look at the word and start its derivation or start its analysis without looking at the context. Anyway, this was off the topic. Aratihi ityukte shatruhu. Asmin sandarbhe Ravanaha. Kidrishaha aratihi. So the three Visheshanas given to Ravana, which describe three different qualities. Each pada has one aspect. Jetaram lokapalanam. Atra sarvatra dvitiya asti. Kimartham aratim amanyata. Atah sarvatra dvitiya vartate. Jetaram lokapalanam. So lokapalanam jeta iti tatra prathamaha gunaha. Anena अस्य इत्युक्ते रावणस्य पराक्रमाधिक्यं ज्ञाप्यते. तस्य सकाशे बहु पराक्रमः आसीत् इति रामः किमर्थम् अचिन्तयत्? रावणः लोकपालानां जेता आसीत्. द्वितीयं स्वमुखैः अर्चितेश्वरम्. अगेन द्वितीया स्वमुखैः अर्चितेश्वरः. दिस इज द सेकंड क्वालिटी. अनेन रावणस्य सकाशे महद् धैर्यं वर्तते इति रामः अचिन्तयत्. तृतीयं तुलितकैलासम्. तुलितकैलासः इति प्रथमायां. तुलितकैलासः इति गुणेन रावणस्य समीपे बाहुबलाधिक्यम् अस्ति इति रामः अमन्यत. अनेन प्रकारेण त्रिभिः विषयैः त्रयः गुणाः रावणस्य सकाशे सन्ति इति अत्र ज्ञापितं वर्तते. क्रमेण पश्यामः. लोकपालानां जेता. लोकपालाः इत्युक्ते दिक्पालाः. Our Vedas have specified 8 different deities for 8 different directions. So starting from east, Indraha, Agnihi, Yamaha, Nirutaha, Varunaha, Vayuhu, Kuberaha and Ishanaha. So all these are 8 deities counting clockwise starting from east. Etan sarvan lokapalan ayam Ravanaha yuddhe jitavan asit. So he had conquered all these 8 lokapalas. Clearly अनेन अस्य बहुपराक्रमः ज्ञाप्यते. अतः अयं रावणः इत्युक्ते मम अग्रे विद्यमानः शत्रुः सामान्यः नास्ति. अयम् 8 लोकपालान् अजयत् इति अत्र आशयः वर्तते. द्वितीयः गुणः स्वमुखैः अर्चितेश्वरः. स्वस्य 10 मुखान् छित्त्वा शिवम् अर्पयित्वा शिवस्य पूजां सः कृतवान्. So there is this story that he did tapa for 1000 years and then gave up his one head and then 1000 more years and second head and so on, and at the end of 10,000th year when he was about to give his last remaining head, Shiva appeared and then gave him some vara and so on. So Swamukhaihi Architeshwaraha. Swamukhaha इत्युक्ते स्वस्य मुखः. अर्चितेश्वरः बहुव्रीहि समासः अस्ति. अर्चितः ईश्वरः येन सः अर्चितेश्वरः. Now in general अर्चितेश्वरः as a samasa is okay, परन्तु अत्र अस्मिन् सन्दर्भे किमस्ति? स्वमुखैः अर्चितेश्वरः. This doesn't fit well. Why? अर्चितेश्वरः इति रावणस्य विशेषणम्. अर्चितः ईश्वरः येन सः अर्चितेश्वरः रावणः. स्वमुखैः रावणः makes no sense. स्वमुखैः अर्चितः. अतः अर्चितेश्वर इति शब्दस्य एकः एव अंशः पूर्वभागः
अर्चितः इति स्वमुखैः इत्यनेन सह अन्वेति इत्युक्ते स्वमुखैः अर्चितः स्वमुखार्चितः स्वमुखार्चितः ईश्वरः येन सह स्वमुखार्चितेश्वरः इति भवेत्, परन्तु स्वमुखै इति शब्दः समासे स्थापितः नास्ति, अतः अयम् असमर्थसमासः। परन्तु अत्र अर्थावगमने क्लेशः न वर्तते, अतः अयं समासः अत्र कालिदासेन दत्तः अस्ति। सो स्वमुखैः अर्चितेश्वरः स्वस्य मुखान् छित्त्वा शिवाय सः अर्पितवान् आसीत्। So who has the capability of cutting his own head, and that too not once, twice, but 10 different times? अनेन अस्य बहु धैर्यं धीरस्य भावः अयं ज्ञाप्यते, एक्स्ट्रीम्लि करेजियस्। अतः स्वमुखैः अर्चितेश्वरम् इत्युक्ते मम अग्रे विद्यमानः अयं शत्रुः यान् धैर्यवान् अस्ति यत् सः 10 वारं स्वस्य मुखं छित्त्वा शिवाय अर्पितवान् अस्ति इति अत्र रामेण अचिन्त्यत। तृतीयः शब्दः तुलितकैलासः। तुलितः कैलासः येन सह, the one who weighed the entire Kailasa by putting his hand. So he tried to lift the Kailasa. So he put all his 20 hands below Kailasa and he was able to hold entire Kailasa merely on his hands. Saha yena Kailasah swasya hastaihi गृहीत्वा मापितः अस्ति। तुलितः इत्युक्ते मापितः, संपूर्णं कैलासं भुजाभिः सः तुलितवान् आसीत्, अतः तस्य सकाशे बहु बाहुबलम् अपि विद्यते इति रामः अमन्यत। अनेन प्रकारेण यः सर्वान् लोकपालान् जितवान् अस्ति, स्वस्य मुखानाम् आहुतिं दत्वा शङ्करं पूजितवान् अस्ति, यः च कैलासं मापितवान् अस्ति, तादृशः अयम् अरातिः तं रामः बहु इत्युक्ते बहु पराक्रमी, बहु धैर्यवान्, बहु बलवान् च अमन्यत इति अत्र अस्य श्लोकस्य आशयः वर्तते। कः अन्वयः? लोकपालानां जेतारं स्वमुखैः अर्चितेश्वरं तुलितकैलासम् अरातिं रामः बहु अमन्यत। यः इन्द्रादीन् लोकपालान् जितवान् अस्ति, यः स्वस्य दशानां मुखानाम् अर्पणं कृत्वा शिवस्य अर्चनां कृतवान् अस्ति, तथा च येन स्वस्य बाहुभिः कैलासः अपि मापितः वर्तते, तादृशं शत्रुं रावणं रामः अयं पराक्रमेण धैर्येण बाहुबलेन च श्रेष्ठः वर्तते, अतः मया सह योद्धुं योग्यः अस्ति इति अमन्यत। So this aspect, parakrama, dhairya and bahubala, is not directly present in the shloka, but it is to be understood from each of the individual examples. पुस्तके दत्तः अर्थः, रामः स्वशत्रुं रावणम् इन्द्रादिलोकपालानां जेतारं स्वशिरोभिः होमं विधाय ईश्वरं तोषितवन्तं हस्तैः धृत्वा कैलासं तुलितवन्तं बहुमानयोग्यम् एव अमन्यत। महावीराणाम् इदं लक्षणं यत् प्रतिवीराणां सामर्थ्यं विज्ञाय एव स्वशौर्यप्रदर्शनाय प्रवर्तन्त इति। रघुवंशस्य 12 सर्गस्य 90तमः श्लोकः। तस्य स्फुरति पौलस्त्यः सीता संगमशंसिनी निचखानाधिकक्रोधः शरं सव्येतरे भुजे। इदानीं रावणेन प्रथमः बाणः शरः क्षिप्तः इति आशयः अत्र वर्तते, बट अगेन द रीजन ऑफ थ्रोइंग दैट एरो वेरी ब्यूटिफुली पुट फोर्थ बाय कालिदास। पश्यामः, तस्य स्फुरति पौलस्त्यः सीता संगमशंसिनी निचखान अधिकक्रोधः शरं सव्येतरे भुजे।
सव्य इत्युक्ते वाम, लेफ्ट. सव्येतर, other than savya. Obviously, I'll explain all the grammar later on. Just quickly giving you some background. Savyetara, other than the left. So right. Savyetare bhuje. So on the right arm or on the right biceps, Ravana threw the arrow. अत्र काचित् पीठिका वर्तते आदौ अस्माभिः ज्ञेया. So this particular shloka is based on some observation or some belief in the loka which was very common at that time. So dakshina bhuja kampaha, shivering or sudden shaking of the right bicep or right hand, प्रिया अवाप्तिसूचकः अस्ति. प्रियायाः प्राप्तिसूचकः अस्ति. दक्षिणबाहोः स्फुरणं, the shaking of the right bicep or the right arm, इति प्रियया सह संगमः अचिराद् एव भविष्यति इत्यस्य लक्षणं मन्यते. So this is the observation on which this shloka is based. So Ravana saw Rama's right hand shaking involuntarily, and immediately he concluded that this is possibly an indication that I am going to lose the battle and Rama is going to meet with Sita. And he got extremely angry and he threw his first arrow on the right bicep of Rama. इति अत्र आशयः वर्तते. पश्यामः प्रतिपदार्थं. क्रियापदम निचखान. निचखान technically means to dig. अखनत, विदारितवान्. परन्तु अत्र प्रस्तुत श्लोकस्य सन्दर्भेण क्षिप्तवान् इति वक्तुं शक्यते. खन अवदारणे इति धातुः अस्ति, तस्य लिट् लकारस्य प्रथमपुरुषैकवचनम्. If this would have been lat lakara, everybody would have left Sanskrit in first day. लिट् लकारस्य प्रथमपुरुषस्य एकवचनं निचखान. कहा निचखान? पौलस्त्यः, रावणः निचखान. कीदृशः अयं पौलस्त्यः? How is he described? अधिकक्रोधः. Obviously, he got very angry by looking at this shaking right bicep of Rama. So, अधिकः क्रोधः यस्य सः अतिरिक्तः कोपः बहुक्रुद्धः जातः आसीत्, एतादृशः रावणः बाणं क्षिप्तवान्, शरं निचखान इति आशयः. कुत्र निचखान? तस्य सव्येतरे भुजे. तस्य इत्युक्ते रामस्य, सव्यः इत्युक्ते वामः, लेफ्ट. वामं शरीरं सव्यं स्यात्. The opposite of that, सव्येतर इति बहुव्रीहि समासः. सव्यः इतरः यस्मात् सः. अपसव्यः इति अपि वक्तुं शक्यते. दक्षिणः इति आशयः. अतः दक्षिणे भुजे, तत्र सव्येतरे भुजे इति आशयः. Now there is a small grammatical aspect over here, not required for your exam, but it's very important for you also to know this. So I'm going to spend a few minutes on this. This itara word is in the Sarvadigana. Sarvadigana is the list of all the words which are called as Sarvanama Shabdas. So for example, tad, etad, adas, idam, yushmad, asmad, all these words which are Sarvanama Shabdas in Sanskrit, ete sarve Sarvadigane samavishtaha santi. So sarva, vishwa, ubha, ubhaya, datara, datama, anya, anyatara, itara. Itara iti shabdaha api सर्वादिगणे वर्तते. इदानीं सर्वादिगणे विद्यमानाः शब्दाः इत्युक्ते सर्व इत्यादयः ये शब्दाः, तेषां सप्तमी एकवचनं किं भवति? तस्मिन्, सर्वस्मिन्, पूर्वस्मिन्, अस्मिन्, स्मिन् इति भवति. इतर शब्दस्य अपि सप्तमी एकवचनं इतरस्मिन् इति भवति. परन्तु अत्र किम् उक्तमस्ति? तस्य सव्येतरे भुजे. सव्यतरस्मिन् भुजे इति उक्तं नास्ति, सव्यतरे भुजे. किमर्थम् एतादृशम् उक्तम् अस्ति इति चेत् तत्र पाणिनिना एव कश्चन नियमः कृतः वर्तते. वार्तिककारेण वार्तिकमस्ति तत्र. कोऽपि सर्वनाम सम्यक् शब्दः यदा बहुव्रीहि समासे भागं गृह्णाति तदा तस्य सर्वनामत्वं तस्य समासस्य कृते विनश्यति. इत्युक्ते
इतर इति शब्दः यद्यपि सर्वादिगणे विद्यते तथापि बहुव्रीहि समासस्य विषये संज्ञोपसर्जनीभूताः न सर्वादयः इति कश्चन नियमः अस्ति। अनेन नियमेन समस्तपदस्य सर्वनाम संज्ञा न भवति। Now, if there is no sarvanama samnya, the result will run like Rama Shabda. अतः सव्येतरे इति एव सप्तमी एकवचनस्य रूपं भवति। यदि अत्र सर्वनाम संज्ञा अभविष्यत् तर्हि अत्र सव्यतरस्मिन् इति रूपम् अभविष्यत्। So Kalidasa uses the correct form सव्येतरे भुजे। अत्र व्याकरण अंशः अस्ति। अत्र बहुव्रीहि समासे सर्वनाम संज्ञा न भवति इति नियमः वर्तते। सो सव्येतरे भुजे, भुजः इत्युक्ते बाहुः, अतः रावणः रामस्य दक्षिणस्मिन्, दक्षिण इज सर्वनाम, सो आई सेड दक्षिणस्मिन् बाहौ बाणं क्षिप्तवान्। And how is this dakshina bahu being described? Sphurati, slightly shaking. Sita Sangama Shansini, indicating the Melanam with Sita. So, Kidrishe Savyetare Bhuje, Sita Sangama Shamsini, Tatha च स्फुरति। उभयत्र सप्तमी एकवचनमस्ति, पश्यामः। सीता संगम शंसिनी, सीतया संगमः, तृतीया तत्पुरुषः, सीता संगमः। संगमः इत्युक्ते मेलनं, गंगा यमुना संगमः, मीटिंग टुगेदर। सो प्रियया सह मेलनम। सीता संगमम शंसति इत्युक्ते सूचयति, इंडिकेट्स। सीता संगमम शंसति, तत् सीता संगम शंसी। प्रातिपदिकमस्ति सीता संगम शंसिन्, सप्तमी एकवचनं सीता संगम शंसिनी। अतः कीदृशः भुजः? सीता संगम शंसी भुजः। अतः सप्तमी एकवचनं कीदृशे भुजे? सीता संगम शंसिनी भुजे। अतः because it was indicating melanam with priya, it was slightly shaking. स्फुरति, स्फुर, संचलने, संचलन इत्युक्ते slightly shaking, संचलने इत्यस्य शत्रुप्रत्ययान्तरूपं। सो यः किञ्चित् चलति, यः किञ्चित् प्रस्फुरति, तस्मिन् स्फुरति। अतः रामस्य दक्षिणः बाहुः स्फुरन् आसीत्। तद्दृष्ट्वा इदं स्फुरणं सीतया सह मेलनस्य सूचनां ददाति इति अवगम्य क्रोधितः जातः रावणः तत्र इत्युक्ते दक्षिणस्मिन् बाहौ बाणम् अक्षिपत् इति आशयः। अन्वयं पश्यामः। अधिकक्रोधः पौलस्त्यः तस्य सीतासंगमशंसिनी स्फुरति सव्येतरे भुजे शरं निचखान। रामस्य दक्षिणः बाहुः सीतामेलनं सूचयन् स्फुरन् अस्ति इति दृष्ट्वा क्रोधितः जातः रावणः तस्य दक्षिणस्मिन् बाहौ बाणम् अक्षिपत्। अतीव क्रुद्धः रावणः सीतया सह समागमं सूचयति इव स्पन्दमाने रामस्य दक्षिणभुजे स्पन्दोत्साहं निरुन्धन् इव शरं निखातवान्। This word dakshina bhuje is technically not correct. Dik sankhye cha samjnayam. You should not do a samasa with the dishavachaka words. But assuming dakshina is just the name of that particular bahu, you can do a samasa. Dakshina bhuje spandotshaham nirundhan iva sharam nikhatavan iti pustake dattaha arthaha. रघुवंशस्य द्वादशस्य सर्गस्य एकनवतितमः श्लोकः। रावणस्यापि रामास्तो भित्त्वा हृदयमाशुगः विवेश भुवमाख्यातुम् उरगेभ्य इव प्रियम्। इदानीं पूर्वं रावणेन रामं प्रति बाणः क्षिप्तः आसीत्। अत्र अस्मिन् श्लोके रामेण रावणं प्रति बाणः क्षिप्तः, तस्य वर्णनम् अत्र कालिदासेन कृतं वर्तते। रावणस्य अपि राम अस्तः भित्त्वा हृदयम् आशुगः विवेश भुवम् आख्यातुम्
उरगेभ्यः इव प्रियम्. So here is an utpreksha alankara used. विवेश प्रविष्टवान् प्राविशत् इति लिट् लकारस्य विषधातोः प्रथमपुरुष एकवचनस्य रूपमस्ति. प्रवेशं कृतवान्. कः विवेश? आशुगः. भित्त्वा हृदयम् आशुगः. आशुगः इत्युक्ते शरः. अमरकोशे निर्देशः वर्तते. पृषत्क बाण विशिखा आजिह्मग खग आशुगाः. अस्य व्युत्पत्तिः अपि दातुं शक्यते. आशु इत्युक्ते वेगेन. आशु इति अव्ययमस्ति. वेगेन गच्छति सः आशुगः. अतः आशुगः बाणः प्राविशत्. कीदृशः अयम् आशुगः? रामास्तः. रामास्तः आशुगः. अस्त इति अस धातोः क्त प्रत्ययान्तरूपमस्ति. अस क्षेपणे. अस्त्र word comes from this dhatu itself. असक्षेपणे इत्यस्य क्त प्रत्ययान्तरूपम् अस्तः क्षिप्तः त्यक्तः इति आशयः. रामेण अस्तः रामेण क्षिप्तः त्यक्तः रामास्तः रामबाणः इति अर्थः. अयं शरः अयम् आशुगः भुवं विवेश. कुत्र विवेश? भुवं विवेश भुवं. भू इति दीर्घ उकारान्त स्त्रीलिङ्गे शब्दः. तस्य द्वितीय एकवचनं भुवं. पृथिवीम् इति अर्थः. रामेण त्यक्तः बाणः बहुवेगेन भूमिं प्राविशत्. Now if Rama had thrown the arrow towards Ravana, how did it enter the bhumi? So Ravanasya hridayam bhitva. Not just like that. Ravanasya hridayam bhitva saha bhumim pravishat iti atra ashayah asti. So that's exactly what is written in the first line. Ramastaha ashugaha Ravanasya hridayam bhitva. हृदयम् इत्युक्ते चित्तं, वक्षस्थलं, भित्वा इत्युक्ते tear apart, chitva. Now obviously tear apart doesn't mean Ravana is dead at the moment. Basically made a wound and then it entered the bhumi. So sharaha kim krutva bhumim pravishat, not going through Ravana. Ravana would be dead. Basically that arrow stuck Ravana and then probably returned back and entered into bhumi iti ashayah. So Ravanasya hridayam bhitva ayam Ramastah Ashugah Bhumim Pravishat. And here is where Pratibha starts. Kalidasa gives a very beautiful utpreksha on what happens or how it appears that the bana is entering the bhumi. Sharaha manye kidrisham bhuvam pravishat. How did it appear that the bana is entering that particular land? उरगेभ्यः प्रियम् आख्यातुम् इव. विवेश भुवं श्लोकस्य द्वितीया पंक्तिः. आख्यातुम् उरगेभ्यः इव प्रियम्. उरगः इत्युक्ते सामान्यरूपेण सर्पः भुजङ्गः इति आशयः अस्ति. परन्तु अत्र अस्मिन् सन्दर्भे यू कैन टेक सर्पास् आल्सो, परन्तु उचिततरः अर्थः रावणपीडिताः पातालवासिनः. So because Ravana had conquered all the 8 dishas, Patala was also one of the places where he conquered along with them. And ataha Patala vasinaha sarve Ravanaihi piditaha asan iti chintyate. अतः एते सर्वे उरगाः इत्युक्ते रावणपीडितः पातालवासिनः तेभ्यः इत्युक्ते तेषां कृते प्रियम् आख्यातुं. प्रियम् इत्युक्ते रुचिकरम्, आख्यातुम् इत्युक्ते वक्तुम्. So that bana entered the bhumi as if by taking a good news for those patalavasis. Uragebhyaha priyamakhyatum iva. कीदृशं प्रियम्? इदानीं रामः आगतवान्, रावणः मरिष्यति, तेन च पृथिव्याः भारः न्यूनी भविष्यति. So you won't be tormented for long. इति प्रियवचनम् आख्यातुम् इति सूचयितुमेव मन्ये सः बाणः भूमिं प्राविशत्. रामेण त्यक्तः बाणः मन्ये सर्पेभ्यः पातालवासिभ्यः रावणः अचिराद् मरिष्यति इति शुभवार्तां वक्तुमेव भूमिं प्राविशत्.
Bana is compared to a messenger who is delivering a message. अतः अत्र उत्प्रेक्षालङ्कारः वर्तते. अन्वयं पश्यामः. रामस्तः आशुगः अपि रावणस्य हृदयं भित्त्वा उरगेभ्यः प्रियम् आख्यातुम् इव भुवं विवेश. Ramena Kshiptaha Banaha Api. So this Api is basically for continuing the previous context. Ravana threw an arrow on Rama. Ramaha Api Pratyuttaram Dattavan iti ashayah asti. Ramena Kshiptaha Banaha Api Ravanasya Vakshaha Bhitva Bhumim Pravishat. Manye Saha Ravana Piditebhyaha Patalavasibhyaha. This Krute need not be there. Ravanaha Achiradeva Marishyati इति शुभ संदेशम एव निनाय अनयत. रामेण प्रयुक्तः बाणः रावणं वक्षसि विदार्य पातालवासिभ्यः भुजंगेभ्यः प्रियम् एतद् वृत्तान्तं कथयितुमिव भूमिं प्रविवेश इति पुस्तके दत्तः अर्थः. रघुवंशस्य 12 सर्गस्य 92तमः श्लोकः. वचसैव तयोर्वाक्यम् अस्त्रमस्त्रेण निघ्नतोः अन्योन्यजयसंरम्भो ववृधे वादिनोरिव. इदानीं युद्धं प्रारभत इत्येव आशयः, परन्तु अत्रापि विशेषरूपेण कालिदासेन सः विषयः उक्तः वर्तते. पश्यामः. वचसा इव तयोः वाक्यम् अस्त्रम् अस्त्रेण निघ्नतोः अन्योन्यजयसंरम्भः ववृधे वादिनोः इव. ववृधे इति क्रियापदम्. वृध इति धातोः लिट् लकारस्य इदं रूपम् अवर्धत, ग्रीव, became more and more intense इति आशयः. किं ववृधे? अन्योन्यजयसंरम्भः. अन्योन्यम् इत्युक्ते परस्परं, जयः इत्युक्ते विजयः, victory. Anyonyasya jayaha. So Rama was thinking Ravana might win. Ravana was thinking if I don't perform well, Rama might win. So Anyonyasya jayaha tasya sambhavah asti iti chintayitva manasi samrambhaha ityukte krodhaha avardhata. So by looking at the way Ravana was fighting the battle, Rama started getting anger against Ravana, and exactly the reverse. So Anyonya Jaya Samrambhaha. Anyonya Jaye Samrambhaha. Parasparasya Jayam Chintayitva Krodhaha. Ravanasya Jayasya Sambhavanaya Ramasya Manasi Krodhaha. Ramasya Jayasya Sambhavanaya Cha Ravanasya Manasi Krodhaha. अतः तयोः अन्योन्यजयसंरम्भः ववृधे. रामस्य रावणस्य च परस्परस्य जयं चिन्तयित्वा परस्परं प्रति क्रोधः अवर्धत इति आशयः. इदानीम् अत्र विद्यमानाः अन्ये शब्दाः तयोः इत्यस्य विशेषणरूपेण प्रयुज्यन्ते. कीदृशयोः तयोः? Let's see how this whole thing is arranged. वाक्यं वचसा एव अस्त्रम् अस्त्रेण निघ्नतोः. Everything is there in the first line. वचसा एव वाक्यम् अस्त्रम् अस्त्रेण निघ्नतोः. अर्थं पश्यामः. तत्र सर्वप्रथमं निघ्नतोः इति शत्रुप्रत्ययान्तरूपमस्ति. तयोः इत्यस्य विशेषणम्. अतः षष्ठी द्विवचने नि उपसर्गपूर्वकः हन इति धातुः शत्रन्तस्य पुल्लिङ्गे षष्ठी द्विवचनं हन, हन्ति, हतः, घ्नन्ति. Therefore निघ्नतोः, परस्परं मारयतोः, परस्परं खण्डयतोः इति आशयः. So both Rama and Ravana are described as Nighnan Ramaha and Nighnan Ravanaha. Ataha Shashti Dvivachane Tayoho Nighnatoho. Now this Nighnatoho word is linked in a big sentence. Vakyam Vachasa Eva Astram Astrena Nighnatoho. Atra Vastutaha Nighnatoho iti Ubhayatra Anveti.
सो वाक्यम वचसा निघ्नतोः अस्त्रम अस्त्रेण निघ्नतोः। कः अर्थः? वाक्यं वचसा निघ्नतोः अन्येन कृतस्य वीरालापस्य इत्युक्ते उद्घोषणस्य खण्डनं तौ शब्दैः कृतवन्तौ। So vakyam, sentence, because they were angry at each other, they were abusing or they were saying some agitating words towards each other. So this kind of sentences spoken by Rama were counterattacked by Ravana using similar sentences. And in the same way, this kind of argument done by Ravana was counterattacked by Rama again with similar kind of sentences. So Vakyam Vachasa Nignatoho. Sentences were killed by sentences. अन्येन कृतस्य वीरालापस्य, वीरालापः इत्युक्ते वीरस्य आलापः, वीरस्य वचनानि। सो अन्येन कृतस्य वीरालापस्य खण्डनं तौ शब्दैः कृतवन्तौ। एंड अस्त्रम अस्त्रेण निघ्नतोः, अन्येन कृतस्य अस्त्रप्रहारस्य आयुधस्य उत्तरं तौ अस्त्रेण आयुधेन एव दत्तवन्तौ। अतः परस्परेण ये शब्दाः इत्युक्ते स्वस्य पराक्रमस्य वचनम् अन्यस्य कृतेः अपशब्दाः उक्ताः आसन्, तेषां तौ शब्दैः एव प्रत्युत्तरं दत्तवन्तौ। परस्परेण कृतस्य आयुधप्रहारस्य आयुधप्रहारेण उत्तरं दत्तवन्तौ। सो वचसा एव वाक्यम् अस्त्रेण अस्त्रं निघ्नतोः तयोः अन्योन्यजयसंरम्भः ववृधे। And then katham vavrudhe vadinoho iva. Vadin ityukte vadati saha. The one who argues. Vadati ityukte kevalam bhashate iti na, parantu shastram vadati. Shastra charcham vadati iti ashayah. So shastra sabhayam स्वपक्षं स्थापयितुं वादं करोति, अपरपक्षं च खण्डयितुं ब्रूते, saha vadi iti uchyate. So in a shastra sabha there is a purva paksha and there is some siddhanta paksha, or there is first paksha and second paksha, and they take certain topic and then do a debate against each other. And in that debate, after listening to the arguments of the other party, each party's anger slowly increases. Exactly in the same way, Rama and Ravana's anger avardhata, increased. इति अत्र आशयः अस्ति। यथा शास्त्रसभायां स्वपक्षं स्थापयितुम् अपरपक्षं च खण्डयितुं प्रयुक्तयोः वादिनोः क्रोधः शनैः शनैः वर्धते, तथैव रामरावणयोः अपि क्रोधः परस्परस्य शब्दानां खण्डनसमये, परस्परस्य च अस्त्राणां खण्डनसमये अवर्धत इति अत्र आशयः अस्ति। सो वचसा एव वाक्यम् अस्त्रेण अस्त्रं निघ्नतोः तयोः वादिनोः इव अन्योन्यजयसंरम्भः ववृधे इति आशयः। Now there is another way this shloka can be interpreted. We are associating astram astrena nignatoho and vakyam vachasa nignatoho both to Rama and Ravana. Instead of that, if we take vakyam vachasa nignatoho and associate it with vadinoho, because then that links much better. So vadinaha yatha vachasa vakyam nignanti. How in a shastra debate the words are destroyed with the words, तथैव तस्मिन् युद्धे अस्त्रम् अस्त्रेण रामः रावणः च अहन् इति अपि अन्यः अर्थः अत्र भवितुम् अर्हति। अतः वाक्यं वचसा इव इति शब्दौ तौ इत्युक्ते रामरावणौ इत्यस्य अपेक्षया वादिनोः इत्यत्र अन्वेतुं शक्येते। तादृशं क्रियते चेत् किं भवति? वाक्यं वचसा एव निघ्नतोः वादिनोः इव. The debaters who destroy each other's sentences by sentences. Just like that, astram astrena nignatoho tayoho अन्योन्य जय संरंभः ववृधे.
इति अपि अत्र अर्थः भवितुम् अर्हति. In my opinion, this is actually a better artha. शास्त्रसभायां परस्परस्य पक्षस्य वाक्यानि वाण्या एव वादिनो खण्डयतः तथैव युद्धभूमौ अपि परस्परस्य अस्त्रस्य शब्दं विना रामरावणौ खण्डनं कृतवन्तौ इति आशयः. So this actually fits in a better way. I think one of the commentaries mentions it in this way, but most of the commentaries, including Mallinatha and including your own book, gives the previous meaning that we saw, that the Vachasa Vakyam and Astram Astrena are both linked to Rama Ravana Yuddha itself. So for your exam, you have to follow that particular style. अतः तस्याम् एव पद्धत्याम् अन्वयमपि पश्यामः. वचसा एव वाक्यम् अस्त्रम् अस्त्रेण निघ्नतोः तयोः अन्योन्यजयसंरम्भः वातिनोः इव अवृधे. परस्परयोः वाक्यानि स्ववाक्यैः खण्डयतोः तथा च परस्परयोः अस्त्राणि स्व अस्त्रैः खण्डयतोः रामरावणयोः परस्परस्य जयं विचिन्त्य क्रोधः शास्त्रसभायां वादं कुर्वतोः पण्डितयोः क्रोधसदृशम् इव अवर्धत. पुस्तके दत्तः अर्थः. परस्परजयैषिणौ रामरावणौ वीरालापान् वीरालापैः अस्त्राणि अस्त्रैश्च प्रतिकुर्वन्तौ उभौ अपि तुल्यबलौ इव दृष्टौ इति.